नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै सततं महालक्ष्मै नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मास यै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः हरिभक्तिप्रदा चै च हर्षदात्र्यै नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः वैकुण्ठया महालक्ष्मीर्यालक्ष्मी क्षीरसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नृपानये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिः सुरभिस्सागरे जाता दक्षिणायज्ञकामिनी अदितिर्देववाता त्वं कमला कमलालया स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधार वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा वर्जिता च वरदा शारदा सुभा प्रदात्वाम्च, च हरिदास्य प्रदा परा यया विना जगत् सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वत् सर्वं यया विना सर्वेषां च परा माता सर्वमाधमरूपिणी धन्माद्यकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानं शिशूनां सै सद तथा त्वां सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनान्धस्सु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव सुप्रसन्नस्वरूपात्वं मां प्रसन्ना भवामि ते वैरिग्रस्तञ्च विषयम् देहि मह्यं सनातने अहं यावद्त्वया हीनो बन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च यत्युक्त्वा च महेन्द्रश्च सर्वैः सुरगणैः सः प्रणनामसाश्रुनेत्रो मूर्धा चैव पुनः पुनः ब्रह्मा च शङ्करस्यैव शेषो धर्मस्य केशवः सर्वे च कृपरिहारं सुराधे च पुनः पुनः देवेभ्यश्च वरं दत्वा पुष्पमाला मनोहरं केशवाय ददौ लक्ष्मीः सन्तुष्टा सुरसंसदि ययुर्देवाश्च सन्तुष्टाः स्वं स्वं स्थानं च नारदेवी ययौ हरे स्थानं दृष्ट्वा क्षीरोदसायिनः त्यमतुश्चैव स्वगृहं ब्रह्मे दत्त्वा सुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसञ्झं यः पठे नरः कुबेरतुल्यः स भवेद्राजराजेश्वरो महान् पञ्चलक्षजपेनैव स्तोत्रसिद्धिर्भवे नृणा सिद्धस्तोत्रं यदि पठेन्मा समेकं तु सन्ततं महासुखी च राजेन्द्रो भविष्यति न संशयः इति श्रीदेवी भागवते महापुराणे नवमस्कन्धे द्विचत्वारिंशो वचायः